सेदसादनं श्रीमहागणाधिपतये नमः। ध्यायामि संगते आप्याय स्वसमेतुते वैश्वदसोमवृष्णियं भवावाजस्य संगते तच्छं यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेट भवावाजस्य संगते दधिक्रावन्नो कारिणं जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयगं दुधारिषत् शुक्रमसि ज्योतिरस्तेजोऽसि तेजोदेववसवितोत्पुनः त्वचित्रेण पवित्रेण वसो सूर्यस्य ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूमकेतुभवयेर्तिवीर्नानागन्धैः च अभिश्रीर्याजनो गृहे लक्ष्मीराजस्यामुखे तयामासगुन्द्रो जामति समसश्रेरस्तु समत्वसन्मङ्गलानि भवन्तु नित्यश्रेरस्तु नित्यमङ्गलानि भवन्तु। महाकाय कोटिसूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्व कार्येषु सर्वदा विघ्नेश दामोदराय महासंकल्पना वासुदेव प्रचुनानुद्धा पुरुषोत्तमः अच्युताय हरे श्रीकृष्णाय नमः। श्रीकृष्ण परब्रह्मणे नमो नमः। प्राणान्य उत्तिष्ठन्तु भद्रपिशाचाः यते भविभारकाः एतेषां विरोधेन ब्रह्मकर्मसमारभे ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ दवः ॐ प्रीत्यर्थं तुभे सौम्यमहोदय महाविष्णुज्ञः प्रवर्तमानस्य अद्य पुनः द्वितीयपराब्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादजम्बूद्वीपे भारतवर्षे भरतखण्डे अस्मिन् वर्तमान व्यावहारिकचन्द्रमानेन श्री विश्वावसुनामसंवत्सरे दक्षिणाय पूर्वस्यर्थं श्री उमाचन्द्रमणि देवता प्रातःकालसमये यथाशक्ति पञ्चामृताभिषेकं करिष्ये। ॐ ध्यानम् ओंकारं तदयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमण्यभूतो दैतवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यां मधुते नमः। या कैलस्यवतमा शिवं बभोपदे नमः शिवाद्रव्याय तपतया नमो रुद्रमृडया या ते रुद्रशिवा तनोर्घोरा पावकासिनी तया नर्तनवाचन्तमया गिरिजन्ताभिजागिषि वेषगो अहेगो सर्वान् जम्भयन् सर्वान् चयार्धान्याः असौ यस्ताम्रो अरुणपदभद्रस्वमङ्गलः त्रियोच्यां याचते हस्तैतवः पराता भगवो वपान् अपदत्यधनस्त्वं सहस्रः कृतते तुते श्रीदिव्यानां मुखाशोनसुमना भव वेद्यं धनकवर्धिनो विषमिजो बाणभागमोदान् अने सन्नस्येतव आभुरस्य निषङ्गति याते तिर्मेरुत्तमहस्ते भूपदे नमः उदयनं विश्वाभूतानि तदृष्टो मृडयादिनः तच्छं यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ॐ दक्षं यो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नोऽस्तुद्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः। श्री उमा चन्द्रमौळीश्वरस्वामिने नमः। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मुरोध्योर्मुक्तीयमामृतात् अपमृत्युमभक्तमभेदस्य
पतञ्जलिः अगानो अग्नावः रायस्फोटकं सहस्रम् एते सहस्रमयितं वास मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे तेनान्नेन ध्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ओम शांति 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 या परिमीर्या నెల ఇద్దరు ఇక్కడ ఉంటారు శివ పార్వతుల ప్రతి నెల కళ్యాణం చేసే మూర్తులు అదేనండి. పూర్వ సంకల్ప ప్రకారేణ యజమానస్య గోత్రః వేణుగోపాలరావు అండి. పరిపాలగోత్రస్య వేణుగోపాలరావు నామధేయస్య ధర్మపత్ని సుజాత సుజాత నామధేయవత్యాః రామకృష్ణ పరమహంస రామకేర పరోదక స్నానం సమర్పయామి. ఓం యా పరిమీర్య ఫల అపుష్పాయాశ్చ పుష్పిణీ బృహస్పతి ప్రసోద స్థానమంజం త్వగం హసః. యా పరిమీర్య ఫల పుష్పాయాశ్చ పుష్పిణీ బృహస్పతి ప్రసోద స్థానమంజం త్వగం హసః. या परिवीर्या अपरा पुष्पा याश्च पुष्पिणी बृहस्पति प्रचोदा स्थानमञ्जन्त्वगुंहसः. या परिवीर्या अपरा पुष्पा याश्च पुष्पिणी बृहस्पति प्रचोदा स्थानमञ्जन्त्वगुंहसः. या परिवीर्या अपरा अपुष्पा याश्च पुष्पिणी बृहस्पति प्रचोदा स्थानमञ्जन्त्वगुंहसः. या परिवीर्या फलपुष्पायाश्च पुष्पिणी बृहस्पति प्रचोदा स्थानमञ्जन्त्वगुंहसः. या परिवीर्या फलपुष्पायाश्च पुष्पिणी बृहस्पति प्रचोदा स्थानमञ्जन्त्वगुंहसः. या परिवीर्या याश्च पुष्पिणी बृहस्पति प्रचोदा स्थानमञ्जन्त्वगुंहसः. या परिवीर्या फलपुष्पायाश्च पुष्पिणी बृहस्पतिस्वामिने नमः. नारिकेल फलोदक स्नानं समर्पयामि. स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि. स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि. स्नानानन्तरं शुद्धाग्निं समर्पयामि. अभिनन्दनं ओम नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः. श्रीमन्महादेव श्रीमन्महादेवाय नमः. श्रीमन्महादेवाय नमः. ओम ओम गंधद्वारां दुरारुढां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामेहोपह्वये श्रियं. गंधद्वारां दुरारुढां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामेहोपह्वये श्रियं. श्री श्री उमाचंद्रमौळीश्वर स्वामिने नमः. दोदकस्नानं समर्पयामि. स्नानानन्तरं शुद्धमृत्योर्मुक्षेमामृतात् अपमृत्योभक्षतलभेदस्य पतञ्जिः अधानाग्नावः रायस्फोटकं सहस्रम् एते सहस्रमयितं वास मृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वान् वयजामहे. मृत्यवे स्वाहा मृत्यवे स्वाहा. प्राणानां ग्रन्थिरसि रुद्रो महावेशान्तकः तेनान्नेन
नमो रुद्राय विष्णवे मृत्युर्मे पाहि नमो रुद्राय विष्णवे मृत्युर्मे पाहि दत्वारान्दुरादुर्गम् श्री उमाचन्द्रमौळीश्वर स्वामिने नमः ओम निधनपतये नमः ओम निधनपदान्तिकाय नमः ओम सुवर्णलिंगाय नमः ओम दिव्याय नमः ओम दिव्यलिंगाय नमः ओम भवाय नमः ओम भवलिंगाय नमः पुष्पाणि समर्पयामि नानाविध परिमलपत्रपुष्पाणि समर्पयामि धूपं वनस्पतिं भवयेत् नानागन्धै गृह्यतां श्री महागणाधिपत श्री उमाचन्द्रमौळीश्वर स्वामिने नमः धूपमाघ्रापयामि दीपं दर्शयामि धूपदीपानन्तरं शुद्धाग्निं समर्पयामि धूपदीपानन्तरं शुद्धाग्निं समर्पयामि नैवेद्यं ॐ भवः स्वाहा ओम ओम भगवः स्वाहा ओम दत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् सत्यं वर्तेन परिण्यामि अमृतमस्तु श्री उमाचन्द्रमौळीश्वर स्वामिने नमः नारिकेलसकल भोगे फलान् निवेदयामि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये पाणिं समर्पयामि हस्तोपक्षणेन पादोपक्षणेन शुद्धाग्निं समर्पयामि ताम्बूलात् ఇదిగోండి ఇక్కడ ఉంది पुष्पमालिकान् అది కూడా ఉంది. पुष्पान् समर्पयामि भुगी फलैः कर्पूरे नागवल्लीधरेण मुक्ताचूर्णेन मायिक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं समर्पयामि श्री महाकाली महालक्ष्मी महासरस्वती देव्ये नमः प्रकृते नमः ओम विकृते नमः विज्जने नमः द्रौपदप्रदाय नमः दत्ताय नमः भूते नमः द्रौपदे नमः वाचे नमः परमात्मने नमः पद्मालये नमः पद्मालये नमः पद्मालये नमः श्री नमः स्वाहाय नमः सुधाय नमः सुधाय नमः धन्याय नमः हिरण्मये नमः लक्ष्मी नमः नेत्रवत्साय नमः भावये नमः आदित्ये नमः आदित्ये नमः दीप्ते नमः उद्धार्ये नमः उद्धार्ये नमः कमलाय नमः शान्ताय नमः कामाक्षय नमः कुलसुभाय नमः अनुग्रहप्रदाय नमः बुद्धये नमः अनघाय नमः हरिवल्लभाय नमः अशोकाय नमः अमृताय नमः दीप्ताय नमः लोकसौख्यनाथाय नमः धर्मप्रियाय नमः कर्णाय नमः लोकमात्रे नमः पद्मप्रियाय नमः पद्मास्ते नमः पद्माक्षय नमः पद्मसुन्दर्ये नमः पद्मोद्भवाय नमः पद्ममुख्ये नमः पद्माप्रियाय नमः त्रिकालज्ञानसम्पन्नाय नमः भुवनेश्वर्ये नमः श्री महाराजाय नमः ॐ तद्ब्रह्म ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःसरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं ब्रह्मत्वं प्रजापतिः